ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय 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 फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय परमन्त्रयन्त्रतन्त्राणि छेदय छेदय दुष्टग्रहान् निवारय निवारय दुःखं हर हर व्याधिं नाशय नाशय नमः सम्पन्नय सम्पन्नय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नो गणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि। सर्ववज्रादि स्फोटय स्फोटय। सर्वशत्रूनुच्चाटय उच्चाटय। सर्वसिद्धिं कुरु कुरु। सर्वकार्याणि साधय साधय। गां गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय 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 फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय परमन्त्रयन्त्रतन्त्राणि छेदय छेदय दुष्टग्रहान् निवारय निवारय दुःखं हर हर व्याधिं नाशय नाशय नमः सम्पन्नय सम्पन्नय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नोगणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय। सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु सर्वकार्याणि साधय साधय गां गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय विद्वेषय विद्वेषय। फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय परमन्त्रयन्त्रतन्त्राणि छेदय छेदय दुष्टग्रहान् निवारय निवारय दुःखं हर हर व्याधिं नाशय नाशय नमः सम्पन्नय सम्पन्नय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नोगणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु सर्वकार्याणि साधय साधय गां गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय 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 फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय परमन्त्रयन्त्रतन्त्राणि छेदय छेदय दुष्टग्रहान् निवारय निवारय दुःखं हर हर व्याधिं नाशय नाशय नमः सम्पन्नय सम्पन्नय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नोगणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु। सर्वकार्याणि साधय साधय। गां गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय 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 फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय परमन्त्रयन्त्रतन्त्राणि छेदय छेदय दुष्टग्रहान् निवारय निवारय दुःखं हर हर व्याधिं नाशय नाशय नमः सम्पन्नय सम्पन्नय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नोगणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर। सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु सर्वकार्याणि साधय साधय। गां गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय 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 फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय। परमन्त्रयन्त्रतन्त्राणि छेदय छेदय। दुष्टग्रहान् निवारय निवारय। दुःखं हर हर। व्याधिं नाशय नाशय। नमः सम्पन्नय सम्पन्नय। सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नोगणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु सर्वकार्याणि साधय साधय। गां गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय। सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय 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 फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय परमन्त्रयन्त्रतन्त्राणि छेदय छेदय दुष्टग्रहान् निवारय निवारय दुःखं हर हर व्याधिं नाशय नाशय नमः सम्पन्नय सम्पन्नय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नोगणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु सर्वकार्याणि साधय साधय गां गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये। महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय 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 फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय परमन्त्रयन्त्रतन्त्राणि छेदय छेदय दुष्टग्रहान् निवारय निवारय दुःखं हर हर व्याधिं नाशय नाशय नमः सम्पन्नय सम्पन्नय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नोगणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु सर्वकार्याणि साधय साधय गाङ्गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय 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 फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय परमन्त्रयन्त्रतन्त्राणि छेदय छेदय दुष्टग्रहान् निवारय निवारय दुःखं हर हर। व्याधिं नाशय नाशय। नमः सम्पन्नय सम्पन्नय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नोगणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु सर्वकार्याणि साधय साधय। गां गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय। ह्रीं सर्वभूतबन्धनाय। क्रौं असाध्यकर्षणाय। क्लीं जगत्त्रयवशीकरणाय। सौः सर्वमनः क्षोभणाय। श्रीं महासम्पत्प्रदाय। ग्लौं भूमण्डलाधिपत्यप्रदाय। महाज्ञानप्रदाय। चिदानन्दात्मने। गौरीनन्दनाय। महायोगिने। शिवप्रियाय। सर्वानन्दवर्धनाय। सर्वविद्याप्रकाशप्रदाय। द्रां चिरञ्जीविने। ब्लुं सम्मोहनाय। ॐ मोक्षप्रदाय। फट् वशीकुरु वशीकुरु वौषटाकर्षय। हुं विद्वेषय विद्वेषय विद्वेषय। फट उच्चाटय उच्चाटय। ठः ठः स्तम्भय स्तम्भय। खें खें मारय मारय। शोषय शोषय। परमन्त्रयन्त्रतन्त्राणि छेदय छेदय। दुष्टग्रहान् निवारय निवारय। दुःखं हर हर। व्याधिं नाशय नाशय। नमः सम्पन्नय सम्पन्नय। सर्वपल्लवस्वरूपाय। महाविद्याय। गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नोगणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु सर्वकार्याणि साधय साधय। गां गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः। ॐ क्लीं ह्रीं श्रीं ऐं ग्लौं ॐ ह्रीं क्रौं गं ॐ नमो भगवते श्रीमहागणपतये स्मरणमात्रसन्तुष्टाय सर्वविद्याप्रकाशनाय सर्वकामप्रदाय भवबन्धविमोचनाय ह्रीं सर्वभूतबन्धनाय क्रौं असाध्यकर्षणाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय महाज्ञानप्रदाय चिदानन्दात्मने गौरीनन्दनाय महायोगिने शिवप्रियाय सर्वानन्दवर्धनाय सर्वविद्याप्रकाशप्रदाय द्रां चिरञ्जीविने ब्लुं सम्मोहनाय ॐ मोक्षप्रदाय फट् वशीकुरु वशीकुरु वौषटाकर्षय हुं विद्वेषय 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 फट उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय शोषय शोषय परमन्त्रयन्त्रतन्त्राणि छेदय छेदय दुष्टग्रहान् निवारय निवारय दुःखं हर हर व्याधिं नाशय नाशय नमः सम्पन्नय सम्पन्नय सर्वपल्लवस्वरूपाय महाविद्याय गङ्गणपतये स्वाहा। यन्मन्त्रे क्षितिलाञ्छतफलकं मृत्युश्च वज्राशिषो भूतप्रेतपिशाचका प्रतिहिता निर्घातपातादिव उत्पन्नञ्च समस्तदुःखदुरितम् उच्चाटय उत्पादकं वन्देभीष्टगणपतिं भवभयहरं विघ्नो गणाशं परम्। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये महावीराय दशभुजाय मानन्दकालविनाशनाय मृत्युं हन हन यम यम मद मद कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मूढय मूढय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो गणपते श्वेतार्कगणपतये श्वेतार्कमूलनिवासनाय वासुदेवप्रियाय दक्षप्रजापतिरक्षकाय सूर्यवरदाय कुमारगुरवे ब्रह्मादिसुरावन्दिताय सर्पभूषणाय शशाङ्कशेखराय सर्वमालालङ्देहाय धर्मध्वजाय धर्मवाहनाय त्राहि त्राहि देहि देहि अवतर अवतर गङ्गणपतये वक्रतुण्डगणपतये वरवरद सर्वपुरुषवशङ्कर सर्वदुष्टमृगवशङ्कर सर्वस्ववशङ्कर वशीकुरु वशीकुरु सर्वदोषान् बन्धय बन्धय सर्वव्याधिनिकृन्तय निकृन्तय सर्वविषाणि संहारय संहारय सर्वदारिद्र्यं मोचय मोचय सर्वविघ्नान् छिन्दि छिन्दि सर्ववज्रादि स्फोटय स्फोटय सर्वशत्रूनुच्चाटय उच्चाटय सर्वसिद्धिं कुरु कुरु सर्वकार्याणि साधय साधय गाङ्गिं गुं गै गौं गं गणपतये हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुजा मदनकालविनाशय मृत्युं हन हन कालं संहारय संहारय धम धम मथ मथ त्रैलोक्यं मोहय मोहय ब्रह्मविष्णुरुद्रान् मोहय मोहय अचिन्तबलपराक्रम सर्वव्याधीन् विनाशय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ नमो भगवते महागणपतये महावीर दशभुज मदनकालविनाशय मृत्युं हन हन धम धम मथ मथ कालं संहारय संहारय सर्वग्रहान् चूर्णय चूर्णय नागान् मोटय मोटय रुद्ररूपं त्रिभुवनेश्वर सर्वतोमुखं हुं फट् स्वाहा। ॐ गङ्गणपतये नमः।